श्रीराम जन्मभूमि अयोध्या हैन्द्वाना सप्तमोक्षनगरीषु अन्यतमा वर्तते। अयोध्या मथुरा माया काशी कांची अवंतिका पुरी द्वारवती चैव सप्तैता मोक्षदायिकाः इति ब्राह्मण पुराणे। साकेतं कोसलम् उत्तरकोसलम् इत्यादीनि अपरनामानि सन्ति अयोध्यायाः। स्वतंत्र भारते उत्तर प्रदेशस्य भागोऽस्ति अयोध्या। जैनानां पञ्चतीर्थङ्करा अयोध्यायामेव जन्म प्राप्तवन्तः, तस्मात् तेषांपि पुण्यक्षेत्रम्। एवं बौद्धदा अपि अयोध्या पुण्यप्रदक्षेति परिगण्यते। अयोध्यायाः वर्णनं वाल्मीकेयः रामायणे सविस्तरमस्ति। कोसलो नाम मुदितः स्फीतो जनपदो महान्, निविष्टः सरयूतीरे प्रभूत धनधान्यवान्। अयोध्या नाम नगरी तत्रासील्लोकविश्रुता, मनुना मानवेन्द्रेण या पुरी निर्मिता स्वयं। सरयूनद्याः तीरे अयोध्या नाम समृद्धः प्रदेशः आसीत्, यत्र जनाः सामोदं वसन्ति स्म। एवं अयोध्यादेशः विशालश्चासीत्, मनुना निर्मित आसीत् अयोध्या इत्यपि रामायणे वर्णितम्। अद्य अयोध्या विवादभूमिरस्ति। मुगलवंशीयानां शासनकाले रामजन्मस्थलम् अतिक्रम्य तत्र मुहम्मदीयानाम् आराधनालयस्य निर्माणं कृतवन्तः। कालान्तरे हैन्दवाः तत्रैव राममन्दिरस्य निर्माणार्थं प्रयत्नं कृतवन्तः। तत्पश्चात् राजनैतिकदलनेतारः अस्य विषयस्य वादिनो भूत्वा तेषां स्वार्थतायाः पूरणार्थमपि निरन्तरं प्रयत्नं कुर्वन्तः सन्तीति वयं जानीमः। इदानीमपि अयं विषयः उच्चन्यायालयस्य पुरतः अस्ति। रामायणं भारतस्य चरित्रस्य भागः। रामस्तु जन्मनस्तु सुप्रतिष्ठितः धर्मस्य प्रतिपुरुष। एतत् सर्वम् अयोध्यायाः प्राधान्यास्पदविचाराः।